नमस्ते प्रिय प्रेक्षकाः। अत श्रीमदा मेल्पत्तूर् नारायण भट्टवादेन विरचितात् श्रीमन् नारायणीयात् कपिलावतारमिति चतुर्दशतम दशकात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। समये खलु तत्र कर्दमाख्यो द्रुहिणश्छायाभव स्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वमयुधं समासिषेवे। अतः श्लोकस्य पदच्छेदः समये खलु तत्र कर्दमाख्यः द्रुहिणच्छायाभवः तदीयवाचा धृतसर्गरसः निसर्गरम्यं भगवन् त्वम् अयुधं समासिषेवे। अनन्तरं श्लोकस्य अन्वयः हे भगवन् तत्र खलु समये कर्दमाख्यः द्रुहिणच्छायाभवः तदीयवाचा धृतसर्गरसः निसर्गरम्यं त्वम् अयुधं समासिषेवे। अन्ते श्लोकस्य सारांशश्च तस्मिन् काले ब्रह्मणः छायायाः लब्धजन्मभूः कर्दमः स्वपितुः वाचं निशम्य प्रजासृष्टौ अभिनिवेशि सन् स्वाभाविकरीत्या मनोहरं भवन्तं प्रार्थयन् अयुधवत्सरं यावद् तपः चकार। धन्यवादः।